श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षसूत्रहस्ता च श्वेतचन्दनचर्चिता श्वेतवीणाधरा शुभ्रा श्वेतालङ्कारभूषिता वन्दिता सिद्धगन्धर्वै रञ्जिता सुरदानवैः पूजिता मुनिभिः सर्वैऋषिभिः स्तूयते सदा स्तोत्रेणानीनतां देवीं जगद्धात्रीं सरस्वतीम् ये स्मरन्ति त्रिसन्ध्यायां सर्वां विद्यां लभन्ते ते तां देवीं स्तोत्रेणानीनतां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिसन्ध्यायां सर्वां विद्यां लभन्ते ते सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा।